अथ श्रीकृष्णाष्टकम् भजे ब्रजैकमण्डनम् समस्त पाप खण्डनम् स्वभक्त चित्तरञ्जनम् सदैव नन्दनन्दनम् सुपेच्छ गोच्छ मस्तकम् सुनाद वेणुहस्तकम् अनंगरंग सागरम् नमामि कृष्णनागरम् मनोज गर्भमोचनम् विशाल लोललोचनम् विधूत गोप सोचनम् नमामि पद्मलोचनम् करारविंद भूधरम् स्मितावलोक सुंदरम् महेन्द्र मानदारणम् नमामि कृष्णवारणम् कदंब सून कुंडलम् सुचारु गंड मंडलम् ब्रजांगनैक वल्लभम् नमामि कृष्ण दुर्लभम् यशोदया समोदया स गोपया सनंदया युतम् सुखैकदायकम् नमामि गोपनायकम् सदैव पाद पंकजम् मदीय मानसे निजम् दधानमुत्तमालकम् नमामि नन्दबालकम् समस्त दोष शोषणम् समस्त लोकपोषणम् समस्त गोपमानसम् नमामि नन्दलालसम् भुवो भरावतारकम् भवाब्धिकर्णधारकम् यशोमती किशोरकम् नमामि चित्तचोरकम् द्रगंत कांत भंगिनम् सदा सदाल संगिनम् दिने दिने नवम् नवम् नमामि नंद संभवम् गुणाकरम् सुखाकरम् कृपाकरम् कृपाकरम् सुराद्विसन्निकंदनम् नमामि गोपनंदनम् नवीन गोपनागरम् नवीन केलिलम् पटम् नमामि मेघसुंदरम् तडित प्रभाल सत्पटम् समस्त गोपनंदनम् हृदम्बुजैकनंदनम् नमामि कुंजमाध्यगम् प्रसन्न भानुशोभनम् निकाम कामदायकम् दृगंत चारुसायकम् रसाल बेडुगायकम् नमामि कुंजनायकम् विदग्ध गोपिका मनो मनोज्ञ तल्पसाइनम् नमामि कुंज कानने प्रवृद्ध वहनिपायिनम् किशोर कांति रंजितम् दृगंजनम् सुशोभितम् गजेन्द्र मोक्षकारिणम् नमामि श्रीविहारिणम् यदा तदा यथा तथा तथैव कृष्ण सत्कथा मया सदैव गीयताम् तथा कृपा विधीयताम् प्रमाणिकाष्टकद्वयम् जपत्यधीत्य यः पुमान् भवेत् स नन्दनन्दने भवे भवे सुभक्तिमान् भवेत् स नन्दनन्दने भवे भवे सुभक्तिमान् इति श्रीशङ्कराचार्यकृतम् श्रीकृष्णाष्टकम् सम्पूर्णम्। अथ श्रीकृष्णाष्टकम् भजे ब्रजैकमण्डनम् समस्त पाप खण्डनम् स्वभक्त चित्तरञ्जनम् सदैव नन्दनन्दनम् सुपेच्छ गोच्छ मस्तकम् सुनाद वेणुहस्तकम् अनंगरंग सागरम् नमामि कृष्णनागरम् मनोज गर्भमोचनम् विशाल लोललोचनम् विधूत गोप सोचनम् नमामि पद्मलोचनम् करारविंद भूधरम् स्मितावलोक सुंदरम् महेन्द्र मानदारणम् नमामि कृष्णवारणम्
कदम्बसूनकुण्डलं सुचारुगण्डमण्डलं ब्रजाङ्गनैकवल्लभं नमामि कृष्णदुर्लभं यशोदया समोदया सगोपया सनन्दया युतं सुखैकदायकं नमामि गोपनायकं सदैव पादपङ्कजं मदीयमानसे निजम् दधानमुत्तमालकं नमामि नन्दबालकं समस्तदोषशोषणं समस्तलोकपोषणं समस्तगोपमानसं नमामि नन्दलालसं भुवो भरावतारकं भवाभिकर्णधारकं यशोमती किशोरकं नमामि चित्तचोरकं द्रगन्तकान्तभङ्गिनं सदा सदालसङ्गिनं दिने दिने नवं नवं नमामि नन्दसम्भवं गुडाकरं सुखाकरं कृपाकरं कृपाकरं सुराद्विसन्निकन्दनं नमामि गोपनन्दनं नवीन गोपनागरं नवीन केलिलं पटं नमामि मेघसुन्दरं तडित्प्रभालसत्पटं समस्तगोपनन्दनं हृदम्बुजैकनन्दनं नमामि कुञ्जमाद्यगं प्रसन्नभानुशोभनं निकामकामदायकं दृगन्तचारुसायकं रसालबेडुगायकं नमामि कुञ्जनायकं विदग्धगोपिकामनोमनोज्ञतल्पसायिनं नमामि कुञ्जकानने प्रवृद्धवहनिपायिनं किशोरकान्तिरञ्जितं दृगञ्जनं सुशोभितं गजेन्द्रमोक्षकारिणं नमामि श्रीविहारिणं यदा तदा यथा तथा तथैव कृष्णसत्कथा मया सदैव गीयतां तथा कृपा विधीयतां प्रमाणिकाष्टकद्वयं जपत्यधीत्य यः पुमान् भवेत् स नन्दनन्दने भवे भवे सुभक्तिमान् भवेत् स नन्दनन्दने भवे भवे सुभक्तिमान् इति श्रीशङ्कराचार्यकृतं श्रीकृष्णाष्टकं सम्पूर्णम् अथ श्रीकृष्णाष्टकं भजे ब्रजैकमण्डनं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव नन्दनन्दनं सुपीच्छगोच्छमस्तकं सुनादवेणुहस्तकम् अनङ्गरङ्गसागरं नमामि कृष्णनागरं मनोजगर्भमोचनं विशाललोललोचनं विधूतगोपशोचनं नमामि पद्मलोचनं करारविन्दभूधरं स्मितावलोकसुन्दरं महेन्द्रमानदारणं नमामि कृष्णवारणं कदम्बसूनकुण्डलं सुचारुगण्डमण्डलं ब्रजाङ्गनैकवल्लभं नमामि कृष्णदुर्लभं यशोदया समोदया सगोपया सनन्दया युतं सुखैकदायकं नमामि गोपनायकं सदैव पादपङ्कजं मदीयमानसे निजं दधानमुत्तमालकं नमामि नन्दबालकं समस्तदोषशोषणं समस्तलोकपोषणं समस्तगोपमानसं नमामि नन्दलालसं भुवो भरावतारकं भवाभिकर्णधारकं यशोमती किशोरकं नमामि चित्तचोरकं
द्रगंत कांत भंगिनं सदा सदाल संगिनं दिने दिने नवं नवं नमामि नंद संभवं गुणाकरं सुखाकरं कृपाकरं कृपाकरं सुराद्विसन्निकंदनं नमामि गोपनंदनं नवीन गोपनागरं नवीन केलिलं पटं नमामि मेघसुंदरं तडित प्रभाल सत्पटं समस्त गोपनंदनं हृदंबुजैक नंदनं नमामि कुंजमाध्यगं प्रसन्न भानुशोभनं निकाम कामदायकं दृगंतचारुसायकं रसाल बेडुगायकं नमामि कुंजनायकं विदग्ध गोपिका मनो मनोज्ञ तल्पसाइनं नमामि कुंज कानने प्रवृद्ध वहनिपायिनं किशोर कांति रंजितं दृगंजनं सुशोभितं गजेन्द्र मोक्षकारिणं नमामि श्री विहारिणं यदा तदा यथा तथा तथैव कृष्ण सत्कथा मया सदैव गीयतां तथा कृपा विधीयतां प्रमाणिकाष्टकद्वयं जपत्यधीत्य यः पुमान् भवेत् स नन्द नन्दने भवे भवे सुभक्तिमान् भवेत् स नन्द नन्दने भवे भवे सुभक्तिमान् इति श्रीशङ्कराचार्यकृतम् श्रीकृष्णाष्टकं सम्पूर्णम् अथ श्रीकृष्णाष्टकम् भजे ब्रजैकमण्डनं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव नन्दनन्दनं सुपीच्छगोच्छमस्तकं सुनादवेणुहस्तकम् अनङ्गरङ्गसागरं नमामि कृष्णनागरं मनोजगर्भमोचनं विशाललोललोचनं विधूतगोपशोचनं नमामि पद्मलोचनं करारविन्दभूधरं स्मितावलोकसुन्दरं महेन्द्रमानदारणं नमामि कृष्णवारणम् कदम्बसूनकुण्डलं सुचारुगण्डमण्डलं ब्रजाङ्गनैकवल्लभं नमामि कृष्णदुर्लभं यशोदया समोदया स गोपया स नन्दया युतं सुखैकदायकं नमामि गोपनायकं सदैव पादपङ्कजं मदीयमानसेनिजम् दधानमुत्तमालकं नमामि नन्दबालकं समस्तदोषशोषणं समस्तलोकपोषणं समस्तगोपमानसं नमामि नन्दलालसं भुवो भरावतारकं भवाब्धिकर्णधारकं यशोमती किशोरकं नमामि चित्तचोरकं द्रगन्तकान्तभङ्गिनं सदा सदालसङ्गिनं दिने दिने नवं नवं नमामि नन्दसंभवं गुणाकरं सुखाकरं कृपाकरं कृपाकरं सुराद्विसन्निकन्दनं नमामि गोपनन्दनं नवीन गोपनागरं नवीन केलिलं पटं नमामि मेघसुंदरं तडित प्रभाल सत्पटं समस्त गोपनंदनं हृदंबुजैक नंदनं नमामि कुंजमाध्यगं प्रसन्न भानुशोभनं निकाम कामदायकं दृगंतचारुसायकं रसाल बेडुगायकं नमामि कुंजनायकं
विदग्ध गोपिका मनो मनोज्ञ तल्पसाइनम् नमामि कुंज कानने प्रवृद्ध वहनि पाइनम् किशोर कांति रंजितम् दृगंजनम् सुशोभितम् गजेन्द्र मोक्षकारिणम् नमामि श्री विहारिणम् यदा तदा यथा तथा तथैव कृष्ण सत्कथा मया सदैव गीयताम् तथा कृपा विधीयताम् प्रमाणिकाष्टकद्वयम् जपत्यधीत्य यः पुमान् भवेत् स नन्द नन्दने भवे भवे सुभक्तिमान् भवेत् स नन्द नन्दने भवे भवे सुभक्तिमान् इति श्रीशङ्कराचार्यकृतम् श्रीकृष्णाष्टकम् सम्पूर्णम् अथ श्रीकृष्णाष्टकम् भजे ब्रजैकमण्डनम् समस्तपापखण्डनम् स्वभक्तचित्तरञ्जनम् सदैव नन्दनन्दनम् सुपीच्छगोच्छमस्तकम् सुनादवेणुहस्तकम् अनङ्गरङ्गसागरम् नमामि कृष्णनागरम् मनोजगर्भमोचनम् विशाललोललोचनम् विधूतगोपशोचनम् नमामि पद्मलोचनम् करारविन्दभूधरम् स्मितावलोकसुन्दरम् महेन्द्रमानदारणम् नमामि कृष्णवारणम् कदम्बसूनकुण्डलम् सुचारुगण्डमण्डलम् ब्रजाङ्गनैकवल्लभम् नमामि कृष्णदुर्लभम् यशोदया समोदया स गोपया स नन्दया युतं सुखैकदायकम् नमामि गोपनायकम् सदैव पादपङ्कजम् मदीयमानसे निजम् दधानमुत्तमालकम् नमामि नन्दबालकम् समस्तदोषशोषणम् समस्तलोकपोषणम् समस्तगोपमानसम् नमामि नन्दलालसम् भुवो भरावतारकम् भवाब्धिकर्णधारकम् यशोमती किशोरकम् नमामि चित्तचोरकम् दृगन्तकान्तभङ्गिनम् सदा सदालसङ्गिनम् दिने दिने नवम् नवम् नमामि नन्दसम्भवम् गुडाकरम् सुखाकरम् कृपाकरम् कृपाकरम् सुराद्विसन्निकन्दनम् नमामि गोपनन्दनम् नवीन गोपनागरम् नवीन केलिलम् पटम् नमामि मेघसुन्दरम् तडित्प्रभालसत्पटम् समस्त गोपनन्दनम् हृदम्बुजैकनन्दनम् नमामि कुञ्जमाद्यगम् प्रसन्नभानुशोभनम् निकाम कामदायकम् दृगन्तचारुसायकम् रसालबेडुगायकम् नमामि कुञ्जनायकम् विदग्ध गोपिका मनो मनोज्ञ तल्पसाइनम् नमामि कुंज कानने प्रवृद्ध वहनि पाइनम् किशोर कांति रंजितम् दृगंजनम् सुशोभितम् गजेन्द्र मोक्षकारिणम् नमामि श्री विहारिणम् यदा तदा यथा तथा तथैव कृष्ण सत्कथा मया सदैव गीयताम् तथा कृपा विधीयताम् प्रमाणिकाष्टकद्वयम् जपत्यधीत्य यः पुमान् भवेत् स नन्द नन्दने भवे भवे सुभक्तिमान् भवेत् स नन्द नन्दने भवे भवे सुभक्तिमान् इति श्रीशङ्कराचार्यकृतम् श्रीकृष्णाष्टकम् सम्पूर्णम्
अथ श्री कृष्णाष्टकम्। भजे ब्रजैकमण्डनम् समस्त पाप खण्डनम् स्वभक्त चित्त रंजनम् सदैव नंद नंदनम् सुपेच्छ गोच्छ मस्तकम् सुनाद वेणुहस्तकम् अनंगरंग सागरम् नमामि कृष्णनागरम् मनोज गर्भमोचनम् विशाल लोललोचनम् विधूत गोप सोचनम् नमामि पद्मलोचनम् करारविंद भूधरम् स्मितावलोक सुंदरम् महेन्द्र मानदारणम् नमामि कृष्णवारणम् कदम्ब सून कुंडलम् सुचारु गंड मंडलम् ब्रजांगनैक वल्लभम् नमामि कृष्ण दुर्लभम् यशोदया समोदया सगोपया सनन्दया युतं सुखैकदायकं नमामि गोपनायकं सदैव पादपंकजं मदीयमानसेनिजं दधानमुत्तमालकं नमामि नन्दबालकं समस्तदोषशोषणं समस्तलोकपोषणं समस्त गोपमानसं नमामि नंदलालसं भुवो भरावतारकं भवाभिकर्णधारकं यशोमती किशोरकं नमामि चित्तचोरकं द्रगंत कांत भंगिनं सदा सदालसंगिनं दिने दिने नवम नवम नमामि नंद संभवम् गुणाकरम् सुखाकरम् कृपाकरम् कृपाकरम् सुराद्विसन्निकंदनम् नमामि गोपनंदनम् नवीन गोपनागरम् नवीन केलिलम् पटम् नमामि मेघसुंदरम् तडित प्रभाल सत्पटम् समस्त गोपनंदनम् हृदम्बुजैकनंदनम् नमामि कुंजमाध्यगम् प्रसन्न भानुशोभनम् निकाम कामदायकम् दृगंत चारुसायकम् रसाल बेडुगायकम् नमामि कुंजनायकम् विदग्ध गोपिका मनो मनोज्ञ तल्पसायिनम् नमामि कुंज कानने प्रवृद्ध वहनि पायिनम् किशोर कांति रंजितम् दृगंजनम् सुशोभितम् गजेन्द्र मोक्षकारिणम् नमामि श्री विहारिणम् यदा तदा यथा तथा तथैव कृष्ण सत्कथा मया सदैव गीयतां तथा कृपा विधीयतां प्रमाणिकाष्टकद्वयं जपत्यधीत्य यः पुमान् भवेत् स नन्दनन्दने भवे भवे सुभक्तिमान् भवेत् स नन्दनन्दने भवे भवे सुभक्तिमान् इति श्रीशङ्कराचार्यकृतम् श्रीकृष्णाष्टकम् सम्पूर्णम्। अथ श्रीकृष्णाष्टकम्। भजे ब्रजैकमण्डनम् समस्त पाप खण्डनम् स्वभक्त चित्त रंजनम् सदैव नंद नंदनम् सुपेच्छ गोच्छ मस्तकम् सुनाद वेणुहस्तकम् अनंगरंग सागरम् नमामि कृष्णनागरम् मनोज गर्भमोचनम् विशाल लोललोचनम् विधूत गोप सोचनम् नमामि पद्मलोचनम् करारविंद भूधरम् स्मितावलोक सुंदरम् महेन्द्र मानदारणम् नमामि कृष्णवारणम्
कदंबसून कुंडलम सुचारुगंडमंडलम ब्रजांगनैकवल्लभम नमामि कृष्ण दुर्लभम यशोदया समोदया सगोपया सनंदया युतं सुखैकदायकं नमामि गोपनायकं सदैव पादपंकजं मदीयमानसे निजं दधानमुत्तमालकं नमामि नंदबालकं समस्तदोषशोषणं समस्तलोकपोषणं समस्तगोपमानसं नमामि नंदलालसं भुवो भरावतारकं भवाभिकर्णधारकं यशोमती किशोरकं नमामि चित्तचोरकं द्रगंतकांतभंगिनं सदा सदालसंगिनं दिने दिने नवं नवं नमामि नंदसंभवं गुणाकरं सुखाकरं कृपाकरं कृपाकरं सुराद्विसन्निकंदनं नमामि गोपनंदनं नवीन गोपनागरं नवीन केलिलं पटं नमामि मेघसुंदरं तडित प्रभाल सत्पटं समस्त गोपनंदनं हृदंबुजैकनंदनं नमामि कुंजमाध्यगं प्रसन्न भानुशोभनं निकाम कामदायकं दृगंतचारुसायकं रसाल बेडुगायकं नमामि कुंजनायकं विदग्ध गोपिका मनो मनोज्ञतल्पसायिनं नमामि कुंजकानने प्रवृद्धवहनिपायिनं किशोरकांतिरंजितं दृगंजनं सुशोभितं गजेन्द्र मोक्षकारिणं नमामि श्रीविहारिणं यदा तदा यथा तथा तथैव कृष्ण सत्कथा मया सदैव गीयतां तथा कृपा विधीयतां प्रमाणिकाष्टकद्वयं जपत्यधीत्य यः पुमान् भवेत् स नंदनंदने भवे भवे सुभक्तिमान् भवेत् स नंदनंदने भवे भवे सुभक्तिमान् इति श्री शंकराचार्य कृतं श्री कृष्णाष्टकं संपूर्णम् अथ श्री कृष्णाष्टकं भजे ब्रजैकमंडनं समस्त पाप खंडनं स्वभक्त चित्त रंजनं सदैव नंदनंदनं सुपिच्छ गोच्छ मस्तकं सुनाद वेणुहस्तकं अनंगरंग सागरं नमामि कृष्णनागरं मनोज गर्भमोचनं विशाल लोललोचनं विधूत गोप सोचनं नमामि पद्मलोचनं करारविंद भूधरं स्मितावलोक सुंदरं महेन्द्र मानदारणं नमामि कृष्णवारणं कदंबसूनकुंडलं सुचारुगंडमंडलं ब्रजांगनैकवल्लभं नमामि कृष्णदुर्लभं यशोदया समोदया सगोपया सनंदया युतं सुखैकदायकं नमामि गोपनायकं सदैव पादपंकजं मदीयमानसे निजं दधानमुत्तमालकं नमामि नंदबालकं समस्तदोषशोषणं समस्तलोकपोषणं समस्तगोपमानसं नमामि नंदलालसं भुवो भरावतारकं भवाभिकर्णधारकं यशोमती किशोरकं नमामि चित्तचोरकं
द्रगंत कांत भंगिनं सदा सदाल संगिनं दिने दिने नवं नवं नमामि नंद संभवं गुणाकरं सुखाकरं कृपाकरं कृपाकरं सुराद्विसन्निकंदनं नमामि गोपनंदनं नवीन गोपनागरं नवीन केलिलं पटं नमामि मेघसुंदरं तडित प्रभाल सत्पटं समस्त गोपनंदनं हृदंबुजैक नंदनं नमामि कुंजमाध्यगं प्रसन्न भानुशोभनं निकाम कामदायकं दृगंतचारुसायकं रसाल बेडुगायकं नमामि कुंजनायकं विदग्ध गोपिका मनो मनोज्ञतल्पसायिनं नमामि कुंज कानने प्रवृद्ध वहनिपायिनं किशोर कांतिरंजितं दृगंजनं सुशोभितं गजेन्द्र मोक्षकारिणं नमामि श्री विहारिणं यदा तदा यथा तथा तथैव कृष्ण सत्कथा मया सदैव गीयतां तथा कृपा विधीयतां प्रमाणिकाष्टकद्वयं जपत्यधीत्य यः पुमान् भवेत् स नन्द नन्दने भवे भवे सुभक्तिमान् भवेत् स नन्द नन्दने भवे भवे सुभक्तिमान् इति श्रीशङ्कराचार्यकृतं श्रीकृष्णाष्टकं सम्पूर्णम् अथ श्रीकृष्णाष्टकं भजे व्रजैकमण्डनं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव नन्दनन्दनं सुपिच्छगोच्छमस्तकं सुनादवेणुहस्तकम् अनङ्गरङ्गसागरं नमामि कृष्णनागरं मनोजगर्भमोचनं विशाललोललोचनं विधूतगोपशोचनं नमामि पद्मलोचनं करारविन्दभूधरं स्मितावलोकसुन्दरं महेन्द्रमानदारणं नमामि कृष्णवारणं कदम्बसूनकुण्डलं सुचारुगण्डमण्डलं व्रजाङ्गनैकवल्लभं नमामि कृष्णदुर्लभं यशोदया समोदया स गोपया स नन्दया युतं सुखैकदायकं नमामि गोपनायकं सदैव पादपङ्कजं मदीयमानसेनिजं दधानमुत्तमालकं नमामि नन्दबालकं समस्तदोषशोषणं समस्तलोकपोषणं समस्तगोपमानसं नमामि नन्दलालसं भुवो भरावतारकं भवाब्धिकर्णधारकं यशोमतीकिशोरकं नमामि चित्तचोरकं द्रगन्तकान्तभङ्गिनं सदा सदालसङ्गिनं दिने दिने नवं नवं नमामि नन्दसंभवं गुणाकरं सुखाकरं कृपाकरं कृपाकरं सुराद्विसन्निकन्दनं नमामि गोपनन्दनं नवीन गोपनागरं नवीन केलिलं पटं नमामि मेघसुंदरं तडित प्रभाल सत्पटं समस्त गोपनंदनं हृदंबुजैक नंदनं नमामि कुंजमाध्यगं प्रसन्न भानुशोभनं निकाम कामदायकं दृगंतचारुसायकं रसाल बेडुगायकं नमामि कुंजनायकं
विदग्ध गोपिका मनो मनोज्ञ तल्पसाइनम् नमामि कुंज कानने प्रवृद्ध वहनि पाइनम् किशोर कांति रंजितम् दृगंजनम् सुशोभितम् गजेन्द्र मोक्षकारिणम् नमामि श्री विहारिणम् यदा तदा यथा तथा तथैव कृष्ण सत्कथा मया सदैव गीयताम् तथा कृपा विधीयताम् प्रमाणिकाष्टकद्वयम् जपत्यधीत्य यः पुमान् भवेत् स नन्द नन्दने भवे भवे सुभक्तिमान् भवेत् स नन्द नन्दने भवे भवे सुभक्तिमान् इति श्रीशङ्कराचार्यकृतम् श्रीकृष्णाष्टकम् सम्पूर्णम् अथ श्रीकृष्णाष्टकम् भजे ब्रजैकमण्डनम् समस्तपापखण्डनम् स्वभक्तचित्तरञ्जनम् सदैव नन्दनन्दनम् सुपीच्छगोच्छमस्तकम् सुनादवेणुहस्तकम् अनङ्गरङ्गसागरम् नमामि कृष्णनागरम् मनोजगर्भमोचनम् विशाललोललोचनम् विधूतगोपशोचनम् नमामि पद्मलोचनम् करारविन्दभूधरम् स्मितावलोकसुन्दरम् महेन्द्रमानदारणम् नमामि कृष्णवारणम् कदम्बसूनकुण्डलम् सुचारुगण्डमण्डलम् ब्रजाङ्गनैकवल्लभम् नमामि कृष्णदुर्लभम् यशोदया समोदया स गोपया स नन्दया युतम् सुखैकदायकम् नमामि गोपनायकम् सदैव पादपङ्कजम् मदीयमानसेनिजम् दधानमुत्तमालकम् नमामि नन्दबालकम् समस्तदोषशोषणम् समस्तलोकपोषणम् समस्तगोपमानसम् नमामि नन्दलालसम् भुवो भरावतारकम् भवाब्धिकर्णधारकम् यशोमती किशोरकम् नमामि चित्तचोरकम् दृगन्तकान्तभङ्गिनम् सदा सदालसङ्गिनम् दिने दिने नवम् नवम् नमामि नन्दसम्भवम् गुणाकरम् सुखाकरम् कृपाकरम् कृपाकरम् सुराद्विसन्निकन्दनम् नमामि गोपनन्दनम् नवीन गोपनागरम् नवीन केलिलम् पटम् नमामि मेघसुन्दरम् तडित्प्रभालसत्पटम् समस्त गोपनन्दनम् हृदम्बुजैकनन्दनम् नमामि कुञ्जमाद्यगम् प्रसन्नभानुशोभनम् निकाम कामदायकम् दृगन्तचारुसायकम् रसालबेडुगायकम् नमामि कुञ्जनायकम् विदग्ध गोपिका मनो मनोज्ञ तल्पसाइनम् नमामि कुंज कानने प्रवृद्ध वहनि पाइनम् किशोर कांति रंजितम् दृगंजनम् सुशोभितम् गजेन्द्र मोक्षकारिणम् नमामि श्री विहारिणम् यदा तदा यथा तथा तथैव कृष्ण सत्कथा मया सदैव गीयताम् तथा कृपा विधीयताम् प्रमाणिकाष्टकद्वयम् जपत्यधीत्य यः पुमान् भवेत् स नन्द नन्दने भवे भवे सुभक्तिमान् भवेत् स नन्द नन्दने भवे भवे सुभक्तिमान् इति श्रीशङ्कराचार्यकृतम् श्रीकृष्णाष्टकम् सम्पूर्णम्
अथ श्रीकृष्णाष्टकम् भजे ब्रजैकमण्डनम् समस्त पाप खण्डनम् स्वभक्त चित्त रंजनम् सदैव नंद नंदनम् सुपेच्छ गोच्छ मस्तकम् सुनाद वेणुहस्तकम् अनंगरंग सागरम् नमामि कृष्णनागरम् मनोज गर्भमोचनम् विशाल लोललोचनम् विधूत गोप सोचनम् नमामि पद्मलोचनम् करारविंद भूधरम् स्मितावलोक सुंदरम् महेन्द्र मानदारणम् नमामि कृष्णवारणम् कदम्ब सून कुंडलम् सुचारु गंड मंडलम् ब्रजांगनैक वल्लभम् नमामि कृष्ण दुर्लभम् यशोदया समोदया सगोपया सनन्दया युतं सुखैकदायकं नमामि गोपनायकं सदैव पाद पंकजं मदीय मानसे निजं दधानमुत्तमालकं नमामि नंदबालकं समस्त दोष शोषणं समस्त लोकपोषणं समस्त गोपमानसं नमामि नंदलालसं भुवो भरावतारकं भवाब्धिकर्णधारकं यशोमती किशोरकं नमामि चित्तचोरकं द्रगंत कांत भंगिनं सदा सदालसंगिनं दिने दिने नवं नवं नमामि नंदसंभवं गुणाकरं सुखाकरं कृपाकरं कृपाकरं सुराद्विसन्निकंदनं नमामि गोपनंदनं नवीन गोपनागरं नवीन केलिलं पटं नमामि मेघसुंदरं तडित प्रभाल सत्पटं समस्त गोपनंदनं हृदंबुजैकनंदनं नमामि कुंजमाध्यगं प्रसन्न भानुशोभनं निकाम कामदायकं दृगंत चारुसायकं रसाल बेडुगायकं नमामि कुंजनायकं विदग्ध गोपिका मनो मनोज्ञ तल्पसाइनं नमामि कुंज कानने प्रवृद्ध वहनि पाइनं किशोर कांति रंजितं दृगंजनं सुशोभितं गजेन्द्र मोक्षकारिणं नमामि श्री विहारिणं यदा तदा यथा तथा तथैव कृष्ण सत्कथा मया सदैव गीयतां तथा कृपा विधीयतां प्रमाणिकाष्टकद्वयं जपत्यधीत्य यः पुमान् भवेत् स नंद नंदने भवे भवे सुभक्तिमान् भवेत् स नंद नंदने भवे भवे सुभक्तिमान् इति श्री शंकराचार्य कृतं श्री कृष्णाष्टकं संपूर्णं। जो इस कृष्णाष्टकम स्तुति का पाठ करता है वो भवेत् स नंद नंदने भवे भवे सुभक्तिमान को भगवान कृष्ण का हो जाता है और नंद नंदन उसके हो जाते हैं। पूरा वीडियो देखने के लिए धन्यवाद। चैनल को सब्सक्राइब अवश्य करें, साथ ही बेल आइकन प्रेस करें एवं कमेंट बॉक्स में अपनी राय अवश्य दें। जय श्री राधे, जय श्री कृष्ण।